संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। अहं पठामि, ग्रन्थं पठामि, अहं जानामि, अहं विज्ञानं जानामि, अहं पृच्छामि, अहं यतीन्द्रं पृच्छामि। भवन्तः वदन्तु, कं कं पृच्छन्ति? अहं यतीन्द्रं पृच्छामि। उत्तमम्। अहं सुहासं पृच्छामि। अहं नकुलं पृच्छामि। भवती वदतु। अहं स्वातिं पृच्छामि। अहं रञ्जितां पृच्छामि। वयम् इदानीम् एकम् अभ्यासं कुर्मः। उदाहरणं वदामि। रामः अनन्तं पृच्छति। रामः अनन्तं पृच्छति। बाणचिह्नम् अस्ति। यत्र बाणचिह्नम् अस्ति सः पृच्छति। रामः अनन्तं पृच्छति। वदन्तु। रामः अनन्तं पृच्छति। पुनः वदन्तु। रामः अन्वेषं पृच्छति। रामः अमरं पृच्छति। रामः मालतीं पृच्छति। रामः सुरेशं पृच्छति। रामः गीतां पृच्छति। रामः कां पृच्छति? सर्वे वदन्तु। रामः लतां पृच्छति। रामः रमेशं पृच्छति। रामः रमेशं पृच्छति। उत्तमम्। अनन्तः लतां पृच्छति। लता रमेशं पृच्छति। भारती रमेशं पृच्छति। भारती अमरं पृच्छति। अमरः मालतीं पृच्छति। मालती सुरेशं पृच्छति। गीता सुरेशं पृच्छति। गीता अनन्तं पृच्छति। उत्तम। पृच्छति, पठति, लिखति इत्यादि क्रियापदों के पूर्व में द्वितीया विभक्ति का प्रयोग होता है। अहं गृहतः आगच्छामि। गृहतः आगच्छामि। गृहं गृहतः। अहं विदेशतः आगच्छामि। विदेशः विदेशतः। विद्यालयः विद्यालयतः। आपणः आपणतः। वित्तकोशः वित्तकोशतः। मार्गः मार्गतः। कार्यालयः कार्यालयतः। हिमालयः हिमालयतः। वृक्षः वृक्षतः। वाटिका वाटिकातः। सञ्चिका सञ्चिकातः। स्थालिका स्थालिकातः। नदी नदीतः। लेखनी लेखनीतः। कूपी कूपीतः। मन्दिरं मन्दिरतः। पुष्पं पुष्पतः। समीचीनम्। पेटिका पेटिका अस्ति। एषा का? पेटिका। उपनेत्रम् अस्ति। अहं पेटिकातः उपनेत्रं स्वीकरोमि। पेटिकातः उपनेत्रं स्वीकरोमि। कूप्यां जलमस्ति। कूप्यां किम् अस्ति? कूप्यां जलमस्ति। चषकः अस्ति। अहं कूपीतः जलं स्वीकरोमि। कूपीतः जलं स्वीकरोमि। कूपी कूपीतः। सञ्चिका। अहं सञ्चिकातः पत्रं स्वीकरोमि। सञ्चिकातः पत्रं स्वीकरोमि।
संचिका संचिकातः शारदातः लेखनीं स्वीकरोमि शारदा शारदातः भवन्तः वदन्तु कुतः किं स्वीकरोति अहं यतीन्द्रतः करवस्त्रकं स्वीकरोमि करवस्त्रं स्वीकरोमि अहं यतीन्द्रतः करवस्त्रं स्वीकरोमि उत्तमम् अहं कुशातः लेखनीं स्वीकरोमि कोशतः वदतु अहं कोशतः लेखनीं स्वीकरोमि उत्तमम् अहं शारदातः पुस्तकं स्वीकरोमि उत्तमम् अहं सुहासतः करवस्त्रं स्वीकरोमि पुनः वदतु अहं सुहासतः करवस्त्रं स्वीकरोमि उत्तमम् अहम् आनयामि वित्तकोशतः धनम् आनयामि नदीतः जलम् आनयामि वदन्तु भवन्तः कुतः किम् आनयन्ति यतीन्द्रः वदतु अहम् अरण्यतः फलम् आनयामि उत्तमम् अहम् आपणतः पुस्तकम् आनयामि पुनः वदतु अहम् आपणतः पुस्तकम् आनयामि उत्तमम् अहं विपणितः घटीम् आनयामि उत्तमम् अहं शालातः पुस्तकम् आनयामि शालातः पुनः वदतु अहं शालातः पुस्तकम् आनयामि अहं विद्यालयतः सुधाखण्डम् आनयामि अहं वाटिकातः पुष्पम् आनयामि उत्तमम् अहम् उत्तरं वदामि भवन्तः प्रश्नं कुर्वन्तु गङ्गा हिमालयतः प्रवहति गङ्गा कुत्र प्रवहति गङ्गा कुतः प्रवहति पृच्छन्तु रामः विद्यालयतः आगच्छति रामः कुतः आगच्छति गीता विपणितः गच्छति गीता कुतः गच्छति सीता अरण्यतः आगच्छति सीता कुतः आगच्छति उत्तमम् गङ्गा हिमालयतः प्रवहति गङ्गा कुतः प्रवहति कुतः प्रवहति प्रश्नं कुर्वन्तु गङ्गा हिमालयतः प्रवहति गङ्गा कुतः प्रवहति रामः विद्यालयतः आगच्छति रामः कुतः आगच्छति सीता अरण्यतः गच्छति सीता कुतः गच्छति लता विपणितः आगच्छति लता कुतः आगच्छति लता विपणितः आगच्छति लता कुतः आगच्छति फलं वृक्षतः पतति फलं कुतः पतति पुनः पृच्छन्तु फलं कुतः पतति न फलं न फलं वदन्तु फलं फलं वृक्षतः पतति फलं कुतः पतति रामः अरण्यतः नयति रामः कुतः नयति बाबूलालः वित्तकोशतः आगच्छति बाहुलालः कुतः आगच्छति वाहनं मार्गतः पतति वाहनं कुतः पतति। पिछले पाठ से हमने ये जाना है कि जब किसी शब्द के अंत में तह जोड़ दिया जाए तब वह शब्द पंचमी विभक्ति का अर्थ देता है। अहं गच्छामि अहम् आपणं गच्छामि आपणतः मन्दिरं गच्छामि मन्दिरतः वित्तकोशं गच्छामि वित्तकोशतः विपणिं गच्छामि विपणितः गृहम् आगच्छामि भवन्तः वदन्तु कुतः कुत्र गच्छन्ति वदन्ति वा वदतु आदित्यः वदतु अहं विद्यालयं गच्छामि विद्यालयतः मन्दिरं गच्छामि मन्दिरतः आपणं गच्छामि आपणतः गृहम् आगच्छामि उत्तमम्
अहं विद्यालयं गच्छामि। विद्यालयतः हिमालय गच्छामि। हिमालयतः गृहम् आगच्छामि। उत्तमम्। अहं मन्दिरं गच्छामि। मन्दिरतः मृगालयं गच्छामि। मृगालयतः विद्यालयं गच्छामि। विद्यालयतः पुनः गृहम् आगच्छामि। उत्तमम्। अहं विद्यालयं गच्छामि। विद्यालयतः हिमालयं गच्छामि। हिमालयतः स्वर्गं गच्छामि। स्वर्गतः पुनः गृहम् आगच्छामि। उत्तमम्। रमानन्दः अस्ति। रमानन्दः प्रवासं करोति। सः कुतः कुत्र गच्छति इत्यस्मिन् विषये वयम् एकम् अभ्यासं कुर्मः। रमानन्दः लखनौ गच्छति। रमानन्दः कुत्र गच्छति? रमानन्दः लखनौ गच्छति। लखनौतः नागपुरं गच्छति। नागपुरतः बेङ्गलूरु गच्छति। बेङ्गलूरुतः चेन्नै गच्छति। चेन्नैतः रामेश्वरं गच्छति। रामेश्वरतः अहमदाबादं गच्छति। अहमदाबादं गच्छति। वदन्तु। अहमदाबादं गच्छति। अहमदाबादतः लखनौ गच्छति। उत्तमम्। अहं पठामि। अहं ज्ञानार्थं पठामि। पिपासा अस्ति। अहं जलं पिबामि। पिपासा निवारणार्थं जलं पिबामि। आनन्दार्थं नृत्यं करोमि। शान्त्यर्थं ध्यानं करोमि। अहं ज्ञानार्थं रामायणं पठामि। भवान् ज्ञानार्थं किं पठति? अहं ज्ञानार्थं रामायणं पठामि। उत्तमम्। अहम् आनन्दार्थं गीतं गायामि। भवान् आनन्दार्थं किं करोति? अहम् आनन्दार्थं नृत्यं करोमि। उत्तमम्। शारदा वदतु, आनन्दार्थं किं करोति? अहम् आनन्दार्थं पश्यामि। आनन्दार्थं पठति। आनन्दार्थं क्रीडति। आनन्दार्थं क्रीडति। अहं पठनार्थं ग्रन्थालयं गच्छामि। पठनार्थं ग्रन्थालयं गच्छामि। पठनार्थं कुत्र कुत्र गच्छति? अहं पठनार्थं न, प्रमोदः वदतु। पठनार्थं शालां गच्छामि। पठनार्थं ग्रन्थालयं गच्छति। उत्तमम्। पठनार्थं विद्यालयं गच्छामि। औषधार्थं औषधालयं गच्छति। रमेशः पठनार्थं विद्यालयं गच्छति। पठनार्थं किमर्थं विद्यालयं गच्छति? सर्वे वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। किमर्थं विद्यालयं गच्छति? पठनार्थं विद्यालयं गच्छति। पुनः वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। उत्तमम्। रमेशः पठनार्थं विद्यालयं गच्छति। अहम् उत्तरं वदामि, भवन्तः प्रश्नं वदन्तु। राधाकृष्णः विद्यालयं गच्छति। राधाकृष्णः पठनार्थं विद्यालयं गच्छति। राधाकृष्णः किमर्थं विद्यालयं गच्छति? राधाकृष्णः किमर्थं विद्यालयं गच्छति? पुनः वदन्तु। राधाकृष्णः किमर्थं विद्यालयं गच्छति? सीता पठनार्थं ग्रन्थालयं गच्छति। सीता किमर्थं ग्रन्थालयं गच्छति? रामः ध्यानार्थं मन्दिरं गच्छति। रामः किमर्थं मन्दिरं गच्छति? आनन्दार्थं दूरदर्शनं पश्यति। आनन्दार्थं किमर्थं पश्यति? आनन्दार्थं किमर्थं गच्छति वा? न।
किमर्थं दूरदर्शनं पश्यति किमर्थं दूरदर्शनं पश्यति वदन्तु किमर्थं दूरदर्शनं पश्यति आनन्दार्थं दूरदर्शनं पश्यति किमर्थं दूरदर्शनं पश्यति औषधार्थं चिकित्सालयं गच्छति किमर्थं चिकित्सालयः गच्छति फलार्थम् उद्यानं गच्छति किमर्थम् उद्यानं गच्छति भोजनार्थम् उपाहारमन्दिरं गच्छति किमर्थम् उपाहारमन्दिरं गच्छति पठनार्थं सखीगृहं गच्छति किमर्थं सखीगृहं गच्छति आनंद के लिए, शांति के लिए, संतोष के लिए इन सबों का प्रश्न किमर्थम शब्द से कर सकते हैं। यतीन्द्रः उत्तिष्ठतु यतीन्द्रः उत्तिष्ठति यतीन्द्रः किं करोति यतीन्द्रः उत्तिष्ठति आदित्यः उत्तिष्ठतु यतीन्द्रः उत्तिष्ठति आदित्यः अपि उत्तिष्ठति यतीन्द्रः उत्तिष्ठति आदित्यः अपि उत्तिष्ठति आदित्यः उपविशतु आदित्यः उपविशति यतीन्द्रः अपि उपविशति यत् आदित्यः उपविशति यतीन्द्रः अपि उपविशति श्रीनिके लिखतु शारदा अपि लिखतु श्रीनिका लिखति शारदा अपि लिखति श्रीनिका लिखति शारदा अपि लिखति नाटकं पश्यति चित्रम् अपि पश्यति नाटकं पश्यति चित्रम् अपि पश्यति अहं वाक्यद्वयं वदामि रामः गच्छति कृष्णः गच्छति भवन्तः वदन्तु रामः गच्छति कृष्णः अपि गच्छति वदन्ति वा रामः गच्छति कृष्णः गच्छति रामः गच्छति कृष्णः अपि गच्छति रमेशः उपविशति कृष्णः उपविशति रमेशः उपविशति कृष्णः अपि उपविशति मैं हिंदी जानती हूँ, संस्कृत भी जानती हूँ। यहाँ भी शब्द के स्थान पर अपि शब्द का प्रयोग किया गया है। यतीन्द्र उत्तिष्ठतु आगच्छतु अस्तु आगच्छामि जलं पिबतु अस्तु पिबामि गच्छतु अस्तु गच्छामि भवान् गायति वा अस्तु गायतु पठति संस्कृतं मास्तु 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 अहं ताडयामि अस्तु ताडयतु वदतु अस्तु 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 देवः प्रत्यक्षः भवति सः भवान् पृच्छति अथवा भवती पृच्छति विद्यां ददातु धनं ददातु देवः किं वदति तथास्तु किं वदति तथास्तु अस्तु शब्द का प्रयोग हम स्वीकारात्मक अर्थ में करते हैं, जैसे अस्तु आगच्छामि अस्तु पिबामि वयम् इदानीम् एकं सुभाषितं शृणुमः षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता षड्दोषाः पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता वयम् इदानीं यत् सुभाषितं श्रुतवन्तः
तस्य अर्थः एवमस्ति। यः पुरुषः ऐश्वर्यमिच्छति, समृद्धिम् इच्छति, अभिवृद्धिम् इच्छति, संपदमिच्छति, सः एतान् सर्वान् दोषान् दूरीकुर्यात्। के ते दोषाः? निद्रा। सर्वत्र निद्रा न करणीया। तन्द्रा सर्वदा निद्रावस्थायामेव भवति, तथा न भवेत्। तन्द्रा न भवेत्। भयं, सर्वेषु विषयेषु भयं न भवेत्। क्रोधः, कोपः, यत्र यत्र आवश्यकता अस्ति तत्र कोपः करणीयः। यत्र कोपस्य आवश्यकता नास्ति तत्र क्रोधः न दर्शनीयः। आलस्यं, वयं तु सर्वदा विद्यार्थिनः एव। जीवने सर्वस्मिन् क्षणे अपि वयं शिक्षणं प्राप्नुमः। अतः अस्मासु कदापि आलस्यं न भवेत्। दीर्घसूत्रता। कार्यम् अद्य करोमि, न श्वः करोमि, परश्वः करोमि, परश्वः सायंकाले करोमि, एवं विलम्बः न भवेत्। अद्यतनकार्यम् अद्य करोमि, इदानीमेव करोमि इति एवं भवेत्। तात्पर्य, कल्याण चाहने वाले पुरुषों के द्वारा निद्रा, तंद्रा, क्रोध, भय, आलस्य और दीर्घ सूत्रता, इन 6 दोषों का त्याग कर देना चाहिए। अहम् इदानीम् एकं लघु कथां वदामि। कश्चन आश्रमः, तत्र धौम्यः इति महर्षिः पाठयति स्म। बहु शिष्याः तस्य समीपे पठनार्थम् आगच्छन्ति स्म। एकदा महती वृष्टिः आसीत्। क्षेत्रं सर्वम् अपि जलपूर्णम् आसीत्, जलप्रवाहः आसीत्। धौम्यः शिष्यम् आह्वयति, वदति अपि। शिष्य, कृषिक्षेत्रं सर्वं जलपूर्णमस्ति, सर्वत्र प्रवाहः अस्ति, अतः कुत्रापि जलबन्धः नष्टः स्यात्। भवान् कृषिक्षेत्रं गत्वा तत् निवारयतु इति वदति। शिष्यः कृषिक्षेत्रं गच्छति, सर्वत्र पश्यति। एकत्र जलबन्धः नष्टः अस्ति। शिष्यः चिन्तयति, यत्र जलबन्धः नष्टः अस्ति तत्र मृत्तिकां स्थापयति, किन्तु जलप्रवाहः अधिकः अस्ति इति कारणतः तत् न तिष्ठति। बहु जलं तत्र गच्छति। अतः शिष्यः चिन्तयति, किं करोमि? एवं करोमि इति चिन्तयति। स्वस्य शरीरमेव तत्र स्थापयति, स्वशिरः स्थापयति, जलबन्धं सम्यक् करोति। एवं जलबन्धं सम्यक् कर्तुं स्वशरीरं स्थापयित्वा तत्र जलबन्धस्य समीकरणं करोति। किञ्चित् समयानन्तरं शिष्यः न आगतः। गुरुः चिन्तयति, शिष्यः कुत्र गतः? न आगतः इति चिन्तयित्वा कृषिक्षेत्रं गच्छति, तत्र पश्यति। शिष्यः जलबन्धे स्वशरीरं स्थापयित्वा शयनं कृतवान् अस्ति। गुरुः तं पश्यति।
गुरोः शिष्यं दृष्ट्वा अतीव आनन्दः भवति। सः अतीव सन्तुष्टः तस्मै ज्ञानं ददाति। सन्तोषेण तम् आलिङ्गति च। एवं स्वशरीरेण जलबन्धं समीकृत्य गुरोः वचनस्य परिपालनं कृतवान्। कर्तव्यं सम्यक् रीत्या समापितवान्। सः एव शिष्यः अस्ति आरुणिः इति। तस्य उद्दालकः इति अपरं नामधेयम् अस्ति। अहो शिष्यस्य कर्तव्यपरता। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः।